अथ श्री महामृत्युंजय कवचम्। श्री गणेशाय नमः। भैरव उवाच शृणुष्व परमेशानि कवचम् मनमुखोदितम् महामृत्युंजयायस्य न देयम् परमाद्युतम् यम् धृत्वा यम् पठित्वा च श्रुत्वा च कवचोत्तमम् त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी तदेव वर्णयिष्यामि तौ प्रीत्या वरानने तथापि परमं तत्त्वं न दात्वयं दुरात्मने विनियोगः। अस्य श्री महामृत्युंजय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युंजयो महारुद्रो देवता ॐ बीजं जुं शक्तिः श्रः कीलकम् हौमिति तत्त्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः। ॐ चंद्रमंडल मध्यस्थं रुद्रं भाले चिन्तयन्ततं तत्रस्तं चिन्तयेत् साध्यं मृत्युं प्राप्नोति जीवति। ॐ जुं सः हों शिरः पातु देवो मृत्युंजयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवो सदाशिवः नीलकण्ठो वृतानेत्रे कपर्दीमेव ताच्छ्रुति त्रिलोचनो वताद्गण्डो नाशामि त्रिपुरान्तकः मुखं पीयूषखद्भृद्दोष्टो मे कृतिकाम्बरः हनुं मे हाटकेशनो मुखं वटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धो स्कन्दपिता पातु हस्तो मे गिरशोऽवतु नखान मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनो तारापतिः पातु वक्षः पशुपतिर्मम कोक्षिं कुबेरवरदः पार्श्वो मे मारशासनः सर्वः पातु तथा नाभिं शूलीयपृष्ठं ममावतु शीर्षनं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दुरुमेन्धकघातकः जागरूको वताञ्जानु जङ्घे मे कालभैरवः गुल्फो पाया जटाधारी पादो मृत्युंजयोऽवतु पादादिमूर्धपर्यन्तं घोरः पातु मे सदा शीर्षः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पातु मृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो उत्तरे मां मनोन्मनः ईशान्यामीश्वरः पाया दागेर्यामग्रिलोचनः नैऋत्यां शम्भुर्व्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिशो सदा पातु महामृत्युंजयस्य मां रणे राजकुले द्यूते विषमे प्राणसंशये पायाद ॐ जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सः ॐ मृत्युंजयः इदिदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रुञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्यति सुखीं पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठे कवचमादरात् सर्वतत्प्रशमं याति मृत्युंजय प्रसादतः धनं पुत्रां सुखं लक्ष्मी मारोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवी सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युंजयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं शवोनिवत्। ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले चिन्तयन्ततं तत्रस्तं चिन्तयेत् साध्यं मृत्युं प्राप्नोति जीवति। ॐ जुं सः हों शिरः पातु देवो मृत्युंजयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवो सदाशिवः
नीलकण्ठो वृतानेत्रे कपर्दीमेव ताच्छ्रुति त्रिलोचनो वताद्गण्डो नाशामि त्रिपुरान्तकः मुखं पीयूषखद्भृद्दोष्टो मे कृतिकाम्बरः हनुं मे हाटकेशनो मुखं वटुकभैरवः कन्धरां कालमथनो गलं गणप्रियो वतु स्कन्धो स्कन्दपिता पातु हस्तो मे गिरशोऽवतु नखान मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनो तारापतिः पातु वक्षः पशुपतिर्मम कोक्षिं कुबेरवरदः पार्श्वो मे मारशासनः सर्वः पातु तथा नाभिं शूलीयपृष्ठं ममावतु शीर्षनं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दुरुमेन्धकघातकः जागरूको वताञ्जानु जङ्घे मे कालभैरवः गुल्फो पाया जटाधारी पादो मृत्युञ्जयो वतु पादादिमूर्धपर्यन्तं घोरः पातु मे सदा शीर्षः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पातु मृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पाया दागेर्यामग्रिलोचनः नैऋत्यां शम्भुर्व्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिशो सदा पातु महामृत्युञ्जयस्य मां रणे राजकुले द्यूते विषमे प्राणसंशये पायाद ॐ जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवो वतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सः ॐ मृत्युञ्जयः इदिदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रुञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्यति सुखीं पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठे कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रां सुखं लक्ष्मी मारोग्यं सर्वसम्पदः प्राप्नुते साधकः सद्यो देवी सत्यं न संशयः इतिदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं शवोनिवत् ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले चिन्तयन्ततं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्नोति जीवति ॐ जुं सः हों शिरः पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं मे ॐ हौं भ्रुवो सदाशिवः नीलकण्ठो वृतानेत्रे कपर्दीमेव ताच्छ्रुति त्रिलोचनो वताद्गण्डो नाशामि त्रिपुरान्तकः मुखं पीयूषखद्भृद्दोष्टो मे कृतिकाम्बरः हनुं मे हाटकेशनो मुखं वटुकभैरवः कन्धरां कालमथनो गलं गणप्रियो वतु स्कन्धो स्कन्दपिता पातु हस्तो मे गिरशोऽवतु नखान मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनो तारापतिः पातु वक्षः पशुपतिर्मम कोक्षिं कुबेरवरदः पार्श्वो मे मारशासनः सर्वः पातु तथा नाभिं शूलीयपृष्ठं ममावतु शीर्षनं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दुरुमेन्धकघातकः जागरूको वताञ्जानु जङ्घे मे कालभैरवः गुल्फो पाया जटाधारी पादो मृत्युञ्जयो वतु पादादिमूर्धपर्यन्तं घोरः पातु मे सदा शीर्षः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं
वपुः पातु मृतेश्वरः। पूर्वे बलविकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो युत्तरे मामनोन्मनः। ईशान्यामीश्वरः पाया दागेर्यामग्रिलोचनः। नैऋत्यां शम्भुर्व्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दश दिशो सदा पातु महामृत्युञ्जयस्य मां। रणे राजकुले द्यूते विषमे प्राणसंशये। पायाद ॐ जुं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ॐ जुं सः ॐ मृत्युञ्जयः। इदिदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रुञ्जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्यति सुखीं पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठे कवचमादरात्। सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः। धनं पुत्रां सुखं लक्ष्मी मारोग्यं सर्वसम्पदः। प्राप्नुते साधकः सद्यो देवी सत्यं न संशयः। इतिदं कवचं पुण्यं महामृत्युञ्जयस्य तु। गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं शवोनिवत्। ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले चिन्तयन्त तं। तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्नोति जीवति। ॐ जुं सः हों शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवो सदाशिवः। नीलकण्ठो वृतानेत्रे कपर्दीमेव ताच्छ्रुति। त्रिलोचनो वताद्गण्डो नाशामि त्रिपुरान्तकः। मुखं पीयूषखद्भृद्दोष्टो मे कृतिकाम्बरः। हनुं मे हाटकेशनो मुखं वटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धो स्कन्दपिता पातु हस्तो मे गिरशोऽवतु। नखान मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनो तारापतिः पातु वक्षः पशुपतिर्मम। कोक्षिं कुबेरवरदः पार्श्वो मे मारशासनः। सर्वः पातु तथा नाभिं शूलपृष्ठं ममावतु। शीर्षनं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पाया दुरुमेन्धकघातकः। जागरूको वताञ्जानु जङ्घे मे कालभैरवः। गुल्फो पाया जटाधारी पादो मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तं घोरः पातु मे सदा। शीर्षः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पातु मृतेश्वरः। पूर्वे बलविकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो युत्तरे मामनोन्मनः। ईशान्यामीश्वरः पाया दागेर्यामग्रिलोचनः। नैऋत्यां शम्भुर्व्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दश दिशो सदा पातु महामृत्युञ्जयस्य मां। रणे राजकुले द्यूते विषमे प्राणसंशये। पायाद ॐ जुं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ॐ जुं सः ॐ मृत्युञ्जयः। इदिदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः
तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धम् हत्वा शत्रुञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्यति सुखीं पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठे कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रां सुखं लक्ष्मी मारोग्यं सर्वसम्पदः प्राप्नुते साधकः सद्यो देवी सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं शवोनिवत् ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले चिन्तयन्ततं तत्रस्तं चिन्तयेत् साध्यं मृत्युं प्राप्नोति जीवति ॐ जुं सः हों शिरः पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं मे ॐ हौं भ्रुवो सदाशिवः नीलकण्ठो वृतानेत्रे कपर्दीमेव ताच्छ्रुति त्रिलोचनो वताद्गण्डो नाशा मे त्रिपुरान्तकः मुखं पीयूषखद्भ्रद्दोष्टो मे कृते काम्बरः हनुं मे हाटकेशनो मुखं वटुकभैरवः कन्धरां कालमथनो गलं गणप्रियो वतु स्कन्धो स्कन्दपिता पातु हस्तो मे गिरशोऽवतु नखान मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनो तारापतिः पातु वक्षः पशुपतिर्मम कोक्षिं कुबेरवरदः पार्श्वो मे मारशासनः सर्वः पातु तथा नाभिं शूलीयपृष्ठं ममावतु शीर्षनं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दुरो मेन्धकघातकः जागरूको वताञ्जानु जङ्घे मे कालभैरवः गुल्फो पाया जटाधारी पादो मृत्युञ्जयो वतु पादादिमूर्धपर्यन्तं घोरः पातु मे सदा शीर्षः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पातु मृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो उत्तरे मामनोन्मनः ईशान्यामीश्वरः पाया दागेर्यामग्रिलोचनः नैऋत्यां शम्भुर्व्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिशो सदा पातु महामृत्युञ्जयस्य मां रणे राजकुले द्यूते विषमे प्राणसंशये पायाद ॐ जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवो वतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सः ॐ मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रुञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्यति सुखीं पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठे कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रां सुखं लक्ष्मी मारोग्यं सर्वसम्पदः प्राप्नुते साधकः सद्यो देवी सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं शवोनिवत् ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले चिन्तयन्ततं तत्रस्तं चिन्तयेत् साध्यं मृत्युं प्राप्नोति जीवति ॐ जुं सः हों शिरः पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं मे ॐ हौं भ्रुवो सदाशिवः नीलकण्ठो वृतानेत्रे कपर्दीमेव ताच्छ्रुति त्रिलोचनो वताद्गण्डो नाशा मे त्रिपुरान्तकः
मुखं पीयूषखद्भृद्दोष्टो मे कृतिकाम्बरः हनुं मे हाटकेशनो मुखं वटुकभैरवः कन्धरां कालमथनो गलं गणप्रियो वतु स्कन्धो स्कन्दपिता पातु हस्तो मे गिरशोऽवतु नखान मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनो तारापतिः पातु वक्षः पशुपतिर्मम कोक्षिं कुबेरवरदः पार्श्वो मे मारशासनः सर्वः पातु तथा नाभिं शूलीयपृष्ठं ममावतु शीर्षनं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दुरुमेन्धकघातकः जागरूकोऽवताञ्जानु जङ्घे मे कालभैरवः गुल्फोपाया जटाधारी पादो मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तं घोरः पातु मे सदा शीर्षः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पातु मृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो उत्तरे मामनोन्मनः ऐशान्यामीश्वरः पाया दागेर्यामग्रिलोचनः नैऋत्यां शम्भुर्व्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिशो सदा पातु महामृत्युञ्जयस्य मां रणे राजकुले द्यूते विषमे प्राणसंशये पायाद ॐ जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सः ॐ मृत्युञ्जयः इदिदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रुञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्यति सुखीं पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठे कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रां सुखं लक्ष्मी मारोग्यं सर्वसम्पदः प्राप्नुते साधकः सद्यो देवी सत्यं न संशयः इतिदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं शवोनिवत् ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले चिन्तयन्ततं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्नोति जीवति ॐ जुं सः हों शिरः पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं मे ॐ हौं भ्रुवो सदाशिवः नीलकण्ठो वृतानेत्रे कपर्दीमेव ताच्छ्रुति त्रिलोचनो वताद्गण्डो नाशां मे त्रिपुरान्तकः मुखं पीयूषखद्भृद्दोष्टो मे कृतिकाम्बरः हनुं मे हाटकेशनो मुखं वटुकभैरवः कन्धरां कालमथनो गलं गणप्रियो वतु स्कन्धो स्कन्दपिता पातु हस्तो मे गिरशोऽवतु नखान मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनो तारापतिः पातु वक्षः पशुपतिर्मम कोक्षिं कुबेरवरदः पार्श्वो मे मारशासनः सर्वः पातु तथा नाभिं शूलीयपृष्ठं ममावतु शीर्षनं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दुरुमेन्धकघातकः जागरूकोऽवताञ्जानु जङ्घे मे कालभैरवः गुल्फोपाया जटाधारी पादो मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तं घोरः पातु मे सदा शीर्षः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पातु मृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो
युत्तरे मां मनोन्मनः एषान्यामीश्वरः पाया दागेर्यामग्रिलोचनः नैऋत्यां शम्भुर्व्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिशो सदा पातु महामृत्युञ्जयस्य मां रणे राजकुले द्यूते विषमे प्राणसंशये पायाद ॐ जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सः ॐ मृत्युञ्जयः इदिदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रुञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्यति सुखीं पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठे कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रां सुखं लक्ष्मी मारोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवी सत्यं न संशयः इतिदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं शवोनिवत् ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले चिन्तयन्ततं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्नोति जीवति ॐ जुं सः हों शिरः पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं मे ॐ हौं भ्रुवो सदाशिवः नीलकण्ठो वृतानेत्रे कपर्दीमेव ताच्छ्रुति त्रिलोचनो वताद्गण्डो नाशा मे त्रिपुरान्तकः मुखं पीयूषखद्भृद्दोष्टो मे कृतिकाम्बरः हनुं मे हाटकेशनो मुखं वटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धो स्कन्दपिता पातु हस्तो मे गिरशोऽवतु नखान मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनो तारापतिः पातु वक्षः पशुपतिर्मम कोक्षिं कुबेरवरदः पार्श्वो मे मारशासनः सर्वः पातु तथा नाभिं शूलीयपृष्ठं ममावतु शीर्षनं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दुरुमेन्धकघातकः जागरूको वताञ्जानु जङ्घे मे कालभैरवः गुल्फो पाया जटाधारी पादो मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तं घोरः पातु मे सदा शीर्षः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पातु मृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः एषान्यामीश्वरः पाया दागेर्यामग्रिलोचनः नैऋत्यां शम्भुर्व्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दश दिशो सदा पातु महामृत्युञ्जयस्य मां रणे राजकुले द्यूते विषमे प्राणसंशये पायाद ॐ जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सः ॐ मृत्युञ्जयः इदिदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रुञ्जयं लभेत्
जयं कृत्वा गृहं देवी सम्प्राप्यति सुखीं पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठे कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः। धनं पुत्रां सुखं लक्ष्मी मारोग्यं सर्वसम्पदः। प्राप्नुते साधकः सद्यो देवी सत्यं न संशयः। इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं शवोनिवत्। ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले चिन्तयन्ततं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्नोति जीवति। ॐ जुं सः हों शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे ॐ हौं भ्रुवो सदाशिवः। नीलकण्ठो वृतानेत्रे कपर्दीमेव ताच्छ्रुति त्रिलोचनो वताद्गण्डो नाशामि त्रिपुरान्तकः। मुखं पीयूषखद्भृद्दोष्टो मे कृतिकाम्बरः। हनुं मे हाटकेशनो मुखं वटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धो स्कन्दपिता पातु हस्तो मे गिरशोऽवतु। नखान मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनो तारापतिः पातु वक्षः पशुपतिर्मम। कोक्षिं कुबेरवरदः पार्श्वो मे मारशासनः। सर्वः पातु तथा नाभिं शूलपृष्ठं ममावतु। शीर्षनं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पाया दुरुमेन्धकघातकः। जागरूकोऽवताञ्जानु जङ्घे मे कालभैरवः। गुल्फो पाया जटाधारी पादो मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तं घोरः पातु मे सदा। शीर्षः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पातु मृतेश्वरः। पूर्वे बलविकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो उत्तरे मामनोन्मनः। ईशान्यामीश्वरः पाया दागेर्यामग्रिलोचनः। नैऋत्यां शम्भुर्व्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिशो सदा पातु महामृत्युञ्जयस्य मां। रणे राजकुले द्यूते विषमे प्राणसंशये। पायाद ॐ जुं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ॐ जुं सः ॐ मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रुञ्जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्यति सुखीं पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठे कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः। धनं पुत्रां सुखं लक्ष्मी मारोग्यं सर्वसम्पदः। प्राप्नुते साधकः सद्यो देवी सत्यं न संशयः। इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं शवोनिवत्। ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले चिन्तयन्ततं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्नोति जीवति। ॐ जुं सः हों शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे ॐ हौं भ्रुवो सदाशिवः। नीलकण्ठो वृतानेत्रे कपर्दीमेव ताच्छ्रुति त्रिलोचनो वताद्गण्डो नाशामि त्रिपुरान्तकः। मुखं पीयूषखद्भृद्दोष्टो मे कृतिकाम्बरः। हनुं मे हाटकेशनो मुखं वटुकभैरवः। कन्धरां कालमथनो
गलं गणप्रियोऽवतु स्कन्धो स्कन्दपिता पातु हस्तो मे गिरशोऽवतु नखान मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनो तारापतिः पातु वक्षः पशुपतिर्मम कोक्षिं कुबेरवरदः पार्श्वो मे मारशासनः सर्वः पातु तथा नाभिं शूलीयपृष्ठं ममावतु शीर्षनं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दुरुमेन्धकघातकः जागरूकोऽवताञ्जानु जङ्घे मे कालभैरवः गुल्फोपाया जटाधारी पादो मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तं घोरः पातु मे सदा शीर्षः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पातु मृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो उत्तरे मामनोन्मनः ऐशान्यामीश्वरः पाया दागेर्यामग्रिलोचनः नैऋत्यां शम्भुर्व्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिशो सदा पातु महामृत्युञ्जयस्य मां रणे राजकुले द्यूते विषमे प्राणसंशये पायाद ॐ जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सः ॐ मृत्युञ्जयः इदिदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रुञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्यति सुखीं पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठे कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रां सुखं लक्ष्मी मारोग्यं सर्वसम्पदः प्राप्नुते साधकः सद्यो देवी सत्यं न संशयः इतिदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं शवोनिवत् ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले चिन्तयन्ततं तत्रस्तं चिन्तयेत् साध्यं मृत्युं प्राप्नोति जीवति ॐ जुं सः हों शिरः पातु देवो मृत्युञ्जयो मम ॐ श्रीं शिवो ललाटं मे ॐ हों भ्रुवो सदाशिवः नीलकण्ठो वृतानेत्रे कपर्दीमेवताच्छ्रुति त्रिलोचनो वताद्गण्डो नाशा मे त्रिपुरान्तकः मुखं पीयूषखद्भृद्दोष्टो मे कृतिकाम्बरः हनुं मे हाटकेशनो मुखं वटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धो स्कन्दपिता पातु हस्तो मे गिरशोऽवतु नखान मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनो तारापतिः पातु वक्षः पशुपतिर्मम कोक्षिं कुबेरवरदः पार्श्वो मे मारशासनः सर्वः पातु तथा नाभिं शूलीयपृष्ठं ममावतु शीर्षनं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पाया दुरुमेन्धकघातकः जागरूकोऽवताञ्जानु जङ्घे मे कालभैरवः गुल्फोपाया जटाधारी पादो मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तं घोरः पातु मे सदा शीर्षः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पातु मृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो उत्तरे मामनोन्मनः ऐशान्यामीश्वरः पाया दागेर्यामग्रिलोचनः नैऋत्यां शम्भुर्व्यान्मां
वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिशो सदा पातु महामृत्युञ्जयस्य मां रणे राजकुले द्यूते विषमे प्राणसंशये पायाद ॐ जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सः ॐ मृत्युञ्जयः इदिदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्री कवचं वार्षयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रुञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्यति सुखीं पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठे कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रां सुखं लक्ष्मी मारोग्यं सर्वसम्पदः प्राप्नुते साधकः सद्यो देवी सत्यं न संशयः इतिदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं शवोनिवत् इति श्री रुद्रामले तन्त्रे श्रीदेवी रहस्ये मृत्युञ्जय कवचं श्री महादेवार्पणमस्तु। ओम श्री शाम्ब सदाशिवाय नमः।